विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीं गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे। न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो। ओं नमः पाणिनिकात्यायन पतञ्जलिभ्यः शब्दविद्यासम्प्रदायप्रवर्तकेभ्यः नमो मुनिभ्यः नमो महद्भ्यः नमो गुरुभ्यः। रामशब्दस्य प्रक्रियां ज्ञातवन्तः वयं। तदनन्तरं सर्वादीनि सर्वनामानि इति सूत्रम् अपि किञ्चित् स्पृष्टम् अस्माभिः। सर्वादीनि सर्वनामानि इति संज्ञासूत्रम् अत्र प्राणिनिना बृहत् संज्ञा कृता। तस्य कारणं विशेषकारणम् अस्ति। सर्वेषां नामानि सर्वनामानि अस्मिन् गणे पठिताः ये शब्दाः ते सर्वे शब्दाः सर्ववाचकाः इत्युक्ते इदानीम् अदस् इति शब्दः अस्ति, सर्वादिगणे पठितः अस्ति। असौ भीमः, असौ कर्णः, असौ अश्वत्थामा इत्यादि वयं वदामः। अतः सर्वेषां नामानि सर्वनामानि इति संगच्छते। इदानीं तद्गुणसंविज्ञानबहुव्रीहिः अत्र अस्ति। सर्वः आदिः येषां तानि सर्वादीनि। सर्वादीनि इत्यस्य विग्रहवाक्यं सर्वः आदिः येषां तानि सर्वादीनि। अतः किं भवति? तद्गुणसंविज्ञानबहुव्रीहिः अस्ति। तद्गुणसंविज्ञानबहुव्रीहिः इत्युक्ते सर्वशब्दोऽपि स्वीकृतः। एवम् उद्भूत अवयवः अनुद्भूत अवयवः इति एतदपि दृष्टं। यदा अत्र सर्वशब्दः समुदायवाचकः, समुदायः द्विप्रकारकः भवति, उद्भूतावयवः अनुद्भूतावयवः इति। यत्र वक्ता समुदायकथनसमये केवलं समुदायमेव इच्छति, न तु अवयवानां परिगणनं न इच्छति, तदा अनुद्भूतावयवः भवति। यदा वक्ता समुदायस्य कथनसमये तदन्तर्गत अवयवानां परिगणनं कर्तुम् इच्छति, तदा उद्भूतावयवः। यदा अनुद्भूतावयवः भवति तदा एकवचनप्रयोगः, यदा उद्भूतावयवः भवति तदा द्विवचन बहुवचनप्रयोगः। इदानीं तस्मिन् दिने मम अनुजः अपि एतस्मिन् विषये पृष्टवान्। इदानीम् उदाहरणमहं दत्तवान्। न हि सर्वः सर्वं जानाति इति मुद्राराक्षसे अस्ति। न हि सर्वः सर्वं जानाति। अत्र चाणक्यः अनुद्भूतावयवत्वेन सर्वशब्दस्य प्रयोगं कृतवान्। अतः एकवचनप्रयोगः। इदानीम् एकं वाक्यं पश्यामः। पाण्डवाः एकनिमिषं। इदानीम् एकम् उदाहरणं पश्यामः। इदानीं सर्वे पाण्डवाः वनम् अगच्छन् इति कथनसमये अस्माकं तात्पर्यं वक्तुः विवक्षा एवमस्ति। तत्र
पाण्डवाः पञ्च सन्ति सर्वे गतवन्तः इति विवक्षा अस्ति। यदा सर्वः पाण्डवः धर्मपरः सर्वः पाण्डवः धर्मपरः इत्युक्ते सर्वः पाण्डवः तत्र पाण्डवः इति समुदायः इत्युक्ते सर्वे धर्मपराः तत्र एकैकोऽपि धर्मपरः परन्तु अस्माभिः विशेषतया अत्र परिगणनं न क्रियते। एतादृशस्थलेषु अनुद्भूतावयवः अत एव एकवचनप्रयोगः, यत्र उद्भूतावयवः तत्र बहुवचनप्रयोगः। सर्वत्र इदानीं लोकः जनः इत्यपि शब्दः अस्ति। लोकः जनः इत्यपि अस्ति, लोकः इत्यपि अस्ति। तत्रापि उद्भूतावयवत्वम् अनुद्भूतावयवत्वं। लोकः एवं चिन्तयति, लोके जनाः एवं चिन्तयन्ति, लोकाः एवं सन्ति इत्यादि प्रयोगः अस्ति किल, तावदेव अत्रापि उद्भूतावयवः अनुद्भूतावयवः। इदानीं सर्वादीनि सर्वनामानि इत्युक्ते सर्वादयः कति सन्ति? सर्वादयः कति सन्ति इत्युक्ते 35 सन्ति। सर्व विश्व उभय डतर डतम अन्यान्यतर त्वत् त्व नेम समासिम पूर्वपरावर दक्षिणोत्तरापराधराणि व्यवस्थायाम् असंज्ञायाम् तदा पूर्व पर अवर दक्षिण उत्तर अपर अधर स्वमज्ञाति धनाख्यायाम् अन्तरं बहिर्योगोपसंव्यानयोः त्यद् तद् यद् एतद् इदम् अदस् एक द्वि युष्मद् अस्मद् भवतु किम् इत्यादि सर्वादीनि। इदानीम् अकारान्तः पुल्लिङ्गः सर्वशब्दः कथं तस्य रूपाणि कथं भवन्ति इति अत्र पश्यामः। सर्वः सर्वौ सर्वे इत्यादि भवति। इदानीं प्रश्नः एवम् अस्ति, सर्वशब्दस्य रामशब्दस्य को भेदः, कुत्र कुत्र भेदः दृश्यते? शारदा भगिनी वक्तुं शक्नोति वा? सर्वशब्दस्य रामशब्दस्य भेदः। प्रथमा विभक्ति बहुवचनं सर्वे इति। अस्तु, प्रथमा विभक्ति बहुवचनम् अन्यत्र अन्ये सर्वं रामशब्द एव। कथं भगिनी? चतुर्थी पंचमी सप्तमी एकवचनं। चतुर्थी पंचमी सप्तमी सर्वाय इति नास्ति, सर्वस्मै इति अस्ति किल। पंचमी मध्येपि षष्ठी बहुवचनं सर्वेषाम् अस्ति, रामाणाम् अस्ति, अत्र सर्वेषाम् अस्ति। एवं व्यत्यासः पञ्चस्थलेषु विद्यन्ते। अत्र रक्तवर्णे अस्ति सर्वे, सर्वस्मै, सर्वस्मात्, सर्वस्मिन्, सर्वेषाम्। एतेषां पञ्च एव प्रक्रिया अस्माभिः इदानीम् अधीयते। यतोहि सर्वशब्दस्य प्रक्रिया इदानीं कथम् अस्ति इत्युक्ते रामशब्दवत् एव। रामः यथा प्रक्रिया, रामशब्दस्य प्रक्रिया यथा अस्ति तथा एव सर्वशब्दस्यापि। सर्वौ इत्यस्यापि स एव। सर्वे इत्यस्य बहुवचनविवक्षायां किं भवति? जशसि इति अग्रिमसूत्रं। जसः शी। इदानीम् एतत् सूत्रं सप्तमाध्याये अस्ति। सप्तमाध्यायस्य प्रथमपादे अस्ति। सप्तमाध्यायस्य प्रथमपादे
अस्ति एतत् सूत्रम् अन्यः विषयः एतत् सूत्रं प्रत्ययाधिकारे नास्ति इदानीं प्रत्ययाधिकारः कुत्र अस्ति प्रत्ययः परश्च इति सूत्रं कुत्र अस्ति तृतीय अध्यायस्य तृतीयाध्याये आरम्भतः पञ्चमाध्याय समाप्तिपर्यन्तं निष्प्रवाणिश्च इति अन्तिमसूत्रं विद्यते तावत्पर्यन्तं प्रत्ययपरश्च इति अधिकारः विद्यते इदानीं जसः शी इत्यस्य शी इति प्रत्ययः नास्ति जसः शी इत्यत्र पदद्वयमस्ति अतो अत्र सूत्रार्थकरणार्थम् अस्माभिः अनुवृत्तिः क्रियते अतो भिस ऐस् इत्यतः अतः इति सर्वनाम्नः स्मै इति इत्यतः सर्वनाम्नः इति अनुवर्तते कृपया अष्टाध्यायीं स्वीकुर्वन्तु बहु प्रधानसूत्रमेतत् अष्टाध्यायी मध्ये एकवारं पश्यन्तु कथम् आगच्छति इति अष्टाध्यायी दर्शनेन एव अनुवृत्तीनां स्मरणं सूत्रार्थस्य स्मरणम् इत्यादि भवति यदि अष्टाध्यायीः न दृश्यते तर्हि अग्रे क्लेशाय भवति अदन्तात् इदानीं सूत्रार्थः कः अतो भिसैस् इति अतः स्वीकृतः तपर्करणमस्ति अतः ह्रस्व अदन्तात् अदन्तात् सर्वनाम्नः परस्य जसः शी स्यात् सर्वनाम्नः इति जी सम्यक् न श्रूयते सर्वनाम्नः इति विभक्तिः का अत्र सर्वनाम्नः इति विभक्तिः का षष्ठी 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 वा पञ्चमी पञ्चमी वा षष्ठी वा तस्मिन्निति निर्दिष्टे पूर्वस्य तस्मादित्युत्तरस्य अत्र सर्वनाम्नः स्मै इत्यत्र तु षष्ठी अस्ति सूत्रे सर्वनाम्नः न सर्वनाम्नः स्मै सर्वनाम्नः स्मै सर्वनाम्नः इत्यत्र पञ्चमी अस्ति सर्वनाम्नस्मै इत्यत्रापि पञ्चमी अस्ति अत्रापि पञ्चमी अस्ति सर्वनाम्नः परस्य जसः शी स्यात् इदानीं सर्व इति प्रातिपदिकं सर्वजस् इति भवति जसः शी इत्युक्ते अलोन्त्यस्य इति अन्त्यादेशः करणीयः वा अत्र सर्वनाम्नः परस्य इति उक्तत्वात् आदेः परस्य इति शी इत्यस्य आदेशः करणीयः वा जस् इत्यस्य आदेशः करणीयः वा अनेकाल्शित् सर्वस्य इति सर्वादेशः करणीयः वा अनेकाल् अस्ति सर्वादेशः करणीयः वा किम् अत्र किं करणीयम् अस्माभिः इति जिज्ञासा विद्यते पाणिनिः तु जसषि इति उक्तवान् अदन्तात् सर्वनाम्नः परस्य जसः शी इति अस्माभिः सूत्रार्थः स्वीकृतः तदनन्तरं जसः शी कुत्र करणीयम् इति प्रश्नः इदानीं इदानीम् एवमस्ति सर्वजस् सर्वशी इति करणीयम् इदानीं जसः सर्वादेशः
कथं करणीयः अनेकाल्त्वात् सर्वादेशः वा इत्यादि जिज्ञासा विद्यते। इदानीं प्रथमः अंशः अत्र द्रष्टव्यः। शी इति प्रत्याधिकारे नास्ति, प्रत्याधिकारे नास्ति, अतः जसः स्थाने शी भवति इति अस्माभिः क्रियते। इदानीं लशक्व तद्धिते इति सूत्रस्य इदानीं वयं चिन्तयामः अत्र शी इत्यस्य शकारः इति। लशक्व तद्धिते इति सूत्रस्य प्रयोगं कर्तुं शक्नुमः वा? शकारः केन सूत्रेण इत् भवति? लशक्व तद्धिते इति सूत्रेण इत् भवति। यतोहि ल श कु अतद्धिते शकारः अस्ति, अतः शित्वात् शकारः यदि भवति चेत् तस्मात् लशक्व तद्धिते इति कर्तुं शक्यते वा इति प्रश्नः। तदा उच्यते प्रत्ययाद् लशक्व तद्धिते इत्यस्य सूत्रार्थः कः? महादेवन महोदय। लकारः शकारः कुवर्गः कवर्गः कवर्गः इत् संज्ञा भवति कदा? प्रत्ययादौ। प्रत्ययादौ। तर्हि प्रत्ययः भवेत्। यदि प्रत्ययः यदि प्रत्ययः अस्ति तर्हि इत् संज्ञा भवति। यदि प्रत्ययः नास्ति इत् संज्ञा न भवति, यतोहि वन ऑफ द कंडीशंस इज नॉट सैटिस्फाइड। अतः इदानीं शी इत्यस्य प्रत्ययत्वम् अस्ति वा? जसः शी, शी इति सुऔजस् इति 21 प्रत्ययेषु तु एक प्रत्ययपट्टिका मध्ये तु नास्ति। अतः अस्माभिः किं क्रियते? इदानीं स्थानिवदादेशो नल् विधौ इति सूत्रमस्ति। सूत्रार्थः कः? स्थानिवदादेशो नल् विधौ सूत्रार्थः दृष्ट्वा वदतु, चिन्ता नास्ति। स्थानिवत् आदेशः अनल् विधौ। आदेशः स्थानिवत् स्यात्, न तु स्थान्यलाश्रय। हाँ, आदेशः स्थानिवत् स्यात् न तु स्थान्यलाश्रय विधौ इत्युक्ते अत्र शी इति आदेशः। स्थानी तु स्थानी इदानीं न निर्दिष्टः। जस् पूर्णत्वं स्थानी वा एकवर्णः एव स्थानी वा इति न निर्दिष्टः। इदानीं स्थानी तु जस् मध्ये अस्ति। शी इति इत्यस्य तु आदेशः इति ज्ञातः। आदेशः स्थानिवत् स्यात्। इदानीं स्थानिवत् स्यात् इत्युक्ते इदानीं स्थानिवद्भावेन अस्माभिः प्रत्ययत्वम् आनीयते। जस् इत्यत्र प्रत्ययत्वम् अस्ति, मनुष्यस्य मनुष्यत्वं यथा अस्ति तथा शी इत्यस्यापि प्रत्ययत्वं, द प्रॉपर्टी ऑफ बीइंग अ प्रत्यय, प्रत्ययत्वम् आनीयते। आनीयते केन? स्थानिवद्भावेन आनीयते। स्थानिवद्भावेन यदा प्रत्ययः आनीयते तदा किं भवति? प्रत्ययत्वम् अस्य अस्ति। यदा प्रत्ययत्वम् अस्य अस्ति तदा लशक्व तद्धिते इति सूत्रस्य प्रवृत्तिः। तदा शकारः इत् भवति। तदा किं भवति? इ इत्येव भवति। एवं सर्वम् आगतम्। इदानीं प्रश्नः एवं पुनः प्रश्नस्य उत्तरं नायातं, यतोहि आदेशः सर्वादेशः करणीयः वा, शित्वात् सर्वादेशः वा, अनेकाल्त्वात् सर्वादेशः वा, अलोन्त्य इति अन्त्यादेशः वा इत्यादि द्रष्टव्यम्। इदानीम् अत्र तु शित्वं नास्ति, यतोहि यदा आदेशः आदेशकरणसमये जसः शी इति सूत्रस्य प्रवृत्तिः। जसः शी इत्यस्य सूत्रार्थः कः? सूत्रार्थः कः? जसशी इत्यत्र अदन्तात् सर्वनाम्नः परस्य जसः शी स्यात् इति सूत्रार्थः। एवं सूत्रस्य प्रवृत्तिः भवति। सूत्रस्य यदा प्रवृत्तिः भवति तदा प्रत्ययत्वं नास्ति। प्रत्ययत्वं नास्ति, इत्संज्ञापि नास्ति। प्रत्ययत्वम् आयाते सति लशक्व तद्धिते इति इत्संज्ञा। इत्संज्ञा नास्ति। इत्संज्ञा नास्ति, अतः शी इत्यस्य अनेकाल्त्वम् अस्ति। श इ इति।
श इ इत्यत्र अनेकाल्त्वम् अस्ति. अनेकाल् इत्युक्ते न एकः, न एकाल्, अनेकाल् अस्ति. अतः षित्वम् अस्ति इति अस्माभिः न वक्तुं शक्यते. षित्वात् सर्वादेशः न कर्तुं शक्यते. अनेकाल्त्वादेव सर्वादेशः करणीयः. यतोहि षि इति अनेकाल् अस्ति, न तु षित्वात्. इदानीं किम् अभवत्? जसः स्थाने षि इति अभवत्. जसः षि इत्युक्ते अनेकाल्त्वात् सर्वादेशः. अतः यावत्पर्यन्तम् आदेशः न भवति तावत्पर्यन्तं प्रत्ययसंज्ञकं नास्ति. यदा प्रत्ययसंज्ञं स्थानिवद्भावेन प्रत्ययसंज्ञा अस्माभिः आनीता तदा लशक्वतद्धिते इति सूत्रस्य प्रवृत्तिः. तदा इत्संज्ञा, शकारस्य इत्संज्ञा, तदनन्तरं इ इति भवति. आदेशकरणात् प्राक् तु प्रत्ययत्वाभावेन इत्संज्ञा एव न भवति. अतः अनेकाल्त्वात् सर्वादेशः. एषः प्रश्नः तु सर्वत्र व्याकरणकुले प्रसिद्धः. जसषि इत्यस्य अनेकाल्त्वात् सर्वादेशः वा षित्वात् सर्वादेशः वा इति प्रश्नः. अत्र अनेकाल्त्वात् सर्वादेशः इति लेखनीयः. अत्र अन्यः अपि अंशः विद्यते. यदा अनेकाल् वा एकाल् वा तत् अनुबन्धसहितेन स्वीक्रियते वा अनुबन्धरहितेन स्वीक्रियते वा? अनुबन्धः नाम इत्संज्ञा. When we are counting a letter is anekal, an akshara, a set of letters is anekal or ekal, do we include the it sanya or do we not include the it sanya? This is a question. Vyakarana niyama says nanubandha kritam anekaltvam. We should na anubandha kritam anekaltvam. Anubandha kritam anekaltvam na. If there is an anubandha and it becomes an anekal because of the anubandha, that should not be counted. Without anubandha, it should be anekal. Yatha ato bisa ais. Without anubandha, without itsanya, it should be anekal. Then you will say, sir, shi ityasya tu shakarasya itsanya bhavati anekaltvam katham agatam iti prashnah bhavitum arhati. Yada adeshah bhavati tada shitvam nasti. तदा प्रत्ययत्वमेव नास्ति. प्रत्ययत्वं नास्ति इति इत्वं नास्ति, षित्वं नास्ति. अतः अनेकाल, षि इति अनेकाल. अनेकाल्त्वात् सर्वादेशः. अवगतं वा? इदानीं सुजाता पुनः एकवारं तदेव उक्तवान्. अवश्यं वदामि. इदानीं जसषि इति सूत्रं विद्यते. अत्र प्रश्नः सर्वजस् इति भवति. सर्वजस् इत्यत्र जस् इत्यस्य षि करणीयः. अलोन्त्यस्य इति जसः अन्त्यसकारस्य आदेशः करणीयः वा? अत्र सर्वनाम्नः परस्य इति सूत्रार्थः विद्यते. अतः आदेः परस्य इति जकारस्य आदि जकारस्य स्थाने आदेशः करणीयः वा? नो चेत् षि इति अनेकाल् अस्ति, षि इति अनेकाल् अस्ति, अनेकाल् षित् सर्वस्य इति आदेशः करणीयः वा? इदानीं लशक्वतद्धिते इति अग्रे सूत्रम् आगच्छति. इत्वं शकारस्य इत्वम् अस्ति, षित्वात् सर्वादेशः करणीयः वा इति चतुर्धा प्रश्नः. We get 4 types of questions when the moment jasaha shi comes. When sarva jas is there, whether we should do antyadesha for sakara or adi adesha for jakara or shi is anekal. We should do with anekal using the sutra anekal shit sarvasya, or we should take anubandha out, which is lashakva taddhite, which is going to come in the future, and then consider E as one al and make anekal shit sarva and use anekal shit sarvasya only because shitva is there. Shitva, shakaraha ityasya saha shit. Shit is there. Therefore,
should we do with shit anekal shit sarvasya with shitva? In anekal shit sarvasya we have two questions, whether it is sarvadesha because of anekal, whether it is sarvadesha because of shit. इति चतुर्धा प्रश्नः. इदानीं प्रश्नस्य समाधानम् एवं, यदा जसः शी इति जसः स्थाने शी भवति, इदानीं शी इत्य जसः शी इति सूत्रं तु सप्तमाध्याये विद्यते. शी इति प्रत्ययः नास्ति, सुप्रत्ययेषु अपि नास्ति. सुप्रत्ययेषु 21 प्रत्ययेषु अपि शी इति प्रत्ययः नास्ति. अतः तस्य प्रत्ययत्वं नास्ति. प्रत्ययत्वं नास्ति इति कारणतः लशक्वतद्धिते इति सूत्रस्य इत्संज्ञा सूत्रस्य प्रवृत्तिरेव नास्ति. यतः लशक्वतद्धिते इति सूत्रं किं वदति? प्रत्ययाद्यौ लशकवर्गः तद्धितवर्जाः प्रत्ययाद्यौ इतः स्युः. इदानीं दिस् इस्, यद्यपि अत्र शकारः अस्ति तथापि प्रत्ययादिः नास्ति, यतः प्रत्ययः एव नास्ति एतत्. अतः इदानीम् अस्माभिः श इत्यस्य इत्संज्ञां कृत्वा, श इत्यस्य इत्संज्ञा कृत्वा अत्र शी इत्यत्र एकाल् अस्ति, अतः अलोन्त्यस्य वा आदेः परस्य इत्यस्य सूत्रस्य प्रवृत्तिः भवेत् इति अस्माभिः वक्तुं न शक्यते. यतोहि शी इदानीम् अनेकाल् अभवत्. शी इदानीम् अनेकाल् अभवत्. एतावत् पर्यन्तम् अवगतं वा महादेव महोदय? अवगतम्. एतावत् पर्यन्तम् अवगतम्. अस्तु. इदानीं शी इत्यस्य प्रत्ययत्वं कथम् आयातम्? इदानीं जस् इत्यस्य स्थाने शी इति आदेशः कृतः. आदेशकरणानन्तरम्, आदेशकरणसमये तु प्रत्ययत्वं नास्ति, षित्वं नास्ति, अतः अनेकाल् अस्ति, अतः अनेकाल्त्वात् सर्वादेशः इति उत्तरं तु लब्धम्. इदानीम् आदेशः अनेकाल्त्वादेव अनेकाल्त्वात् सर्वादेशः इति उत्तरं लब्धम्. इदानीं तदनन्तरं किं क्रियते? शकारस्य इत्संज्ञा क्रियते. इदानीं प्रश्नः, अरे भवद्भिः उक्तं प्रत्ययत्वं नास्ति, अनेकाल् अस्ति, प्रत्ययत्वं नास्ति इति भवद्भिः उक्तम्. इदानीं कथं प्रत्ययत्वम् आयातम् इति उच्यते. तदा अस्माभिः उच्यते आदेशकरणानन्तरम्, आफ्टर् दि आदेशः हैस् कम्, आदेशकरणानन्तरम् अस्य स्थानिवद्भावेन, स्थानिवद् आदेशो अनल्विधौ इति सूत्रेण अत्र स्थानिवद्भावेन स्थानिवद्भावः भवति. स्थानिवद्भावः कस्य भवति? आदेशः स्थानिवत् स्यात्. इदानीं शी इति आदेशः, जस् इति स्थानी, आदेशः स्थानिवत् स्यात्. स्थानिवत् स्यात् इत्युक्ते जस् इत्यत्र प्रत्ययत्वम् अस्ति. द प्रापर्टी ऑफ बीइंग अ प्रत्यय. मनुष्यस्य यथा मनुष्यत्वं सुप्रत्ययत्वम् अस्ति जस् इत्यत्र. अतः शी इत्यस्यापि शकारस्य वा जस् इत्यस्य प्रत्ययः भवति. इदानीम् आदेशः अभवत् किल, सर्वत्र शी इति अभवत्. इदानीं आदेशकरणानन्तरम् आदेशकर्तुं प्रत्ययत्वं न आवश्यकम्. यतोहि अदन्तात् सर्वनाम्नः परस्य जसः शी स्यात्. अदन्तः भवेत् सर्वनामः, सर्व इति अदन्त सर्वनामः, तस्य परस्य जस् अस्ति. जस् इत्यस्य शी करोतु, तस्य प्रत्ययत्वं किमपि न आवश्यकम्. आदेशकरणानन्तरम् इदानीम् अस्माभिः किं क्रियते? प्रत्ययत्वम् आनीयते. यतोहि अस्माभिः अत्र इत्संज्ञा आवश्यकम्. तत्र जसः शी इत्यत्र ईकारः आवश्यकः अस्माकम्. किम् अस्माभिः क्रियते? शी इत्यस्य लशक्वतद्धिते इति सूत्रमेव उपयुज्य इत्संज्ञा क्रियते. स्थानिवद्भावसूत्रम् आनीयते अस्माभिः. स्थानिवद्भावसूत्रं किं करोति? स्थानिवद्भावेन प्रत्ययत्वम् अतिदिशति. स्थानिवद्भाव प्रत्ययत्वम् अतिदिशति. शी इत्यस्य the property of pratyayatva is obtained by स्थानिवद्भाव सूत्र. अतः शी इत्यस्य स्थानिवद्भावेन प्रत्ययत्वम् आयातम्. यदा प्रत्ययत्वम् आयातं तदा लशक्वतद्धिते इति
सूत्रस्य प्रवृत्तिः सूत्रस्य प्रवृत्तिः तदा इ इति अभवत् जस् जस् सर्व जस् सर्व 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 इ सर्व शी इति अभवत् शी इत्यस्य लशक्वतद्धिते इति इत्संज्ञा तदनन्तरं सर्व इ इति अभवत् ततः परम् आद्गुणः सर्वे सर्वे इति अभवत् अवगतं वा समीचीनम् अत्र देर् आर् टु स्टेजस् अत्र प्रधान अंशः यदा प्रश्नः क्रियते अनेकाल्त्वात् सर्वादेशः वा शित्वात् सर्वादेशः वा इति प्रश्नः अलोन्त्यस्य आदेः परस्य इति आदेशः वा इति प्रश्नः क्रियते तदा शी इत्यस्य प्रत्ययत्वं न आयातम् स एव अंशः अस्माभिः स्मर्तव्यः अस्तु इदानीं पुनः एकवारं पठामः सर्वजस् अनेकाल्त्वात् शिस्सर्वस्य प्रश्नः तदनन्तरं जसस्सी अनेकाल्त्वात् सर्वादेशः इति उत्तरं कथम् आगतं सर्वादेशत्वात् प्राक् इत्संज्ञायाः एव अभावात् सर्वादेशत्वात् प्राक् इत्संज्ञा भवितुमर्हति वा सर्वादेशत्वात् प्राक् प्रागवस्थायाम् इत्संज्ञा न भवति यतोहि सूत्रमेव नास्ति इत्संज्ञा भवितव्यं चेत् सूत्रमेव नास्ति इद ஒரு தடவை பிரஸ் பண்ணு एक நிமிஷம் இத ஒரு தடவை பிரஸ் பண்ணிட்டு அப்புறம் பண்ணாக்க வர்க் ஆகும் இது லாக் ஆயிடும் இது லாக் மாதிரி போ டிவி கண்ட்ரோல்னு போடு एवं लशक्वतदिते इत्संज्ञा करणीया अस्माभिः प्रत्ययाद्यः इदानीं जसस्थाने शी आदेशे कृते स्थानिवद्भावेन प्रत्ययत्वम् आनीयते तदा लशक्वतदिते इति इत्संज्ञा भवति आदेशकरणात् प्राक् प्रत्ययत्व अभावेन इत्संज्ञा एव न भवति अतः अनेकाल्त्वात् सर्वादेशो वक्तव्यः न तु शित्वात् इति उत्तरम् यावत्पर्यन्तम् आदेशः न भवति तावत्पर्यन्तं प्रत्ययसंज्ञकमेव नास्ति इति स एव अनेकाल्त्वात् सर्वादेशः इति अत्र अस्ति इदानीं प्रक्रिया तु दृष्टा अस्माभिः एवं सर्वे इति प्रक्रिया अग्रिम सूत्रं सर्वनाम्नस्मै इति सर्वनाम्नस्मै इदानीं सर्वनाम्नस्मै सर्वनाम्नस्मै इत्यपि सप्तमाध्यायस्य सूत्रम् अतः अत्र अतोऽभिसैस् इति अतः स्वीक्रियते ङेर्यः इति ङे इति स्वीक्रियते ङेः इति स्वीक्रियते सो अदन्त सर्वनाम्नः अतः सर्वनाम्नः ङे इत्यस्य स्मै स्यात् सर्वज्ञे इति स्थिते सर्वस्मै इति स्मै सर्वस्मै इति स्मायादेशः स्मै आदेशः एतत् सूत्रं ङेर्यः सूत्रस्य अपवादः ङेर्यः इति सूत्रस्य अर्थः कः ङेर्यः इति सूत्रस्य अर्थः कः ङे स्थाने यकारः आदेशः यकारः आदेशः अत्र अदन्तः अतः अङ्गात् इति किमपि नास्ति वा सूत्रार्थे सम्यक् न श्रूयते सूत्रार्थे ङेर्यः इति सूत्रार्थे अतः अङ्गः आदेशः अतः अतो अङ्गात् परस्य आदेशः इदानीम् अत्रापि अतः अङ्गः अस्ति सर्व इति तु अङ्गम् अदन्तम् अङ्गम् अस्ति यस्मात् प्रत्ययविधिस्तदादि प्रत्ययङ्गम् अतः सर्व इति सर्व इत्यस्य अङ्गसंज्ञा अस्ति अदन्तः अस्ति ङेः यादेशः
अतः सर्वाय इति भवेत्, रामाय इति भवेत्। तदा उच्यते न न न सर्वनाम्नस्मै इति सूत्रं ज्ञेर्यः इति सूत्रस्य अपवादात्मकं सूत्रम्। अस्माकं नियमः अस्ति पर नित्य अंतरंग अपवादानाम् उत्तरोत्तरं बलीयः इति नियमः अस्ति। पर नित्य अंतरंग अपवादानां, यदि परसूत्रं विद्यते, नित्यसूत्रं विद्यते, अंतरंगसूत्रं विद्यते, अपवादसूत्रं विद्यते, तदा उत्तरोत्तरं बलीयः। इदानीम् एतत् अपवादसूत्रं ज्ञेर्यः इत्यस्य, यद्यपि सर्वनाम्नः यदि अस्ति चेत् अदन्तः, तर्हि किं करणीयं? स्मै इति करोतु इति सर्वनाम्नस्मै इति आगच्छति। प्रथमं किं भवति? सर्व इति सर्वज्ञे इति अस्ति, तदा ज्ञेर्यः सूत्रम् आगच्छति। सः पश्यति अदन्तमङ्गमस्ति, अतः मया किं करणीयं? ज्ञे इति अस्ति प्रत्ययः, अहं यादेशं कर्तुं गच्छामि इति यादेशं करोमि इति चिन्तयति। तदा सर्वनाम्नस्मै इति सूत्रम् आगत्य वदति ज्ञेर्यः सूत्रं प्रति, भवतः कार्यमत्र न, यतोहि सर्व इति सर्वनामशब्दः अस्ति। यदा सर्वनामशब्दः अस्ति तदा मम एव कार्यमस्ति। अदन्त सर्वनामः वा मम एव कार्यं, न न न सर्वनामः वा भवतु असर्वनामः वा भवतु, मम तु सर्वत्र कार्यमस्ति। यतोहि अहं तु यत्र सर्वनामः अस्ति तत्रापि गच्छामि, यत्र नामपदमस्ति तत्रापि गच्छामि कार्यं कर्तुम् इति ज्ञेर्यः वदति। तदा सर्वनाम्नस्मै वदति, यत्र सर्वनामः अस्ति तत्र भवान् कृपया मा गच्छतु, मम एव प्रवेशः इति सर्वनाम्नस्मै इति सूत्रम् अहम् अपवादत्वेन अत्र कार्यं करोमि, भवता अत्र नागन्तव्यम् इति सर्वनाम्नस्मै सूत्रं ज्ञेर्यः सूत्रं दृष्ट्वा वदति। तदा ज्ञेर्यः सूत्रम् अस्तु अस्तु, मम कार्यं, ज्ञेर्यः सूत्रं चिन्तयति, मम कार्यं कुत्रापि, मम एव कार्यमस्ति वा कुत्रापि, अस्तु रामशब्दः कृष्णशब्दः सर्वत्र मम कार्यमस्ति, सर्वनाम्नस्मै इति तु कार्यं नास्ति, अस्तु अहं तत्र कार्यं करोमि, सर्वनाम्नस्मै अत्र कार्यं करोतु, अहं तत्र चरितार्थः भवामि, एषः अत्र चरितार्थः भवतु इति एवं रीत्या एव भवति। इदानीं सर्वे अन्यथा सर्वेषां सूत्राणां वैयर्थ्यप्रसङ्गः। इदानीं every sutra which Panini has composed should have a prayojana and it should have a usage. There should be a prayoga where it can be used. If you cannot show a prayoga for a particular sutra, the sutra is termed to be waste. Its existence is questioned. Vaiyarthya prasangaha, Vaiyakarana kule evam vadamaha. Sutranam Vaiyarthya prasangaha. Ataha every sutra tries to think, where is that one place where only I do the work, only I can do the work, that kind of a place kutra asti iti sutram sarvada pashyati, tatra charitartha bhavati. Charitartha nama naan huttidik kannada bhashayam vadanti na porandatike sarthakamaiten. Aham सूत्ररूपेण पाणिनिमुखात् आगतवान्, मम जननस्य प्रयोजनं किम् इत्युक्ते ज्ञेर्यः इति सूत्रस्य प्रयोजनं किम्, ज्ञेर्यः सूत्रस्य उत्पत्तिप्रयोजनं किम्, रामशब्दस्य चतुर्थी विभक्ति एकवचने तस्यैव प्रसक्तिः। अकारान्त यत्र यत्र अकारान्त नामपदं विद्यते तत्र तत्र ज्ञेर्यः इति सूत्रं चरितार्थः भवति। अतः यदा सर्वनाम्नस्मै इति सूत्रम् आगत्य वदति, अहं सर्वनामस्थानं यत्र यत्र सर्वनामपदं भवति तत्र तत्र अहमेव कार्यं करोमि इति यदा सः वदति, तदा
ज्ञेर्यः चिन्तयति अस्तु मम कार्यं तु तत्र अस्ति चलेगा ज्ञेर्यः किमपि न उक्त्वा कार्यम् अत्र कार्यं त्यक्त्वा तत्र गच्छति अवगतं वा अवगतं जि हाँ the prakriya of every letter what Panini has done cannot be waste. There has to be a justification either in the Vedas or in the Laukika Prayoga for the sutra to get originated from Panini's mouth. Panini mukhat agataha ityukte tasya prayojanam asti. इदानीं सर्वनाम्नस्मै इत्यस्यापि प्रयोजनम् अत्र अस्ति ज्ञेर्यः इति सूत्रस्यापि प्रयोजनमस्ति इति वयं वदामश्चेत् तादृश प्रसंगेषु there should be one place where any sutra should be able to do its work independently. Then only the existence of a sutra is said to be fruitful. Otherwise the sutra Mahabhashyakara or somebody Vartikakara will say this sutra is a waste. So or many other Vyakaranas, other Vyakaranas also may term this as some sutra. So this sutra, Panini could have avoided this sutra. So these kind of yuktis are given in Mahabhashya to decide whether a sutra is useful or waste. Sutrasya prayojanam asti va nasti va, vaiyarthya prasangaha asti va nasti va, वैयर्थ्य प्रसंगः आपतति वा इत्यादि द्रष्टुं महाभाष्ये चर्चा क्रियते परन्तु अस्माभिः तदर्थमेव परनित्य अन्तरंग अपवादसूत्रं यत्र यत्र अपवादसूत्रं विद्यते अत्र सर्वनाम्नस्मै इति अपवादसूत्रं ज्ञेर्यः इति सूत्रस्य अपवादसूत्रम् इति ज्ञात्वा अग्रे गन्तव्यम् अग्रिमसूत्रं विद्यते ञसिज्ञोः स्मात्स्मिनौ महोदय सन्देहः ज्ञेयः इति अनुवर्तते ज्ञेः इति षष्ठी एकवचनम् अस्ति किल ज्ञेः इति ज्ञेः इकारान्ते ञि अस्य षष्ठी एकवचनमपि ज्ञेः ञिः तस्य षष्ठी एकवचनं ज्ञेः अस्ति सूत्रस्य अर्थमपि ञि इत्यस्य स्थाने भवितुं शक्यते कुत्र यः आदेशः यत्र ञि अस्ति तत्रापि यः आदेशः कर्तुं शक्यते ज्ञेर्यः इत्यत्र अतः अंगात् परस्य ज्ञेः यादेशः इति ज्ञेः इति तु षष्ठी अस्ति ज्ञेर्यः इत्यस्य तु षष्ठी एव अस्ति न तु पंचमी तत्तु ज्ञायते किल ज्ञेर्यः इति षष्ठी अस्ति षष्ठी एव इकारान्त ञि इकारान्त तत्रापि षष्ठी एकवचनं मे भवति मेः भवति इकारान्त एव ङि इति अत्र ञे इति स्थाने ञे यादेशः ञे इति वर्णस्य करणीयम् एकारान्तः My doubt is, me is actually Shashti Ekavachanam of me, which is Ikaranta. Correct. But there is no Ekaranta Pullinga Shabda, me, I do not see anything in Shabdanam. So, me iti Varnasya Shashti Ekavachanam Katham me he bhavati. ज्ञेः न भव अत्र सु औजस् अम् औषस् ताभ्यां बिस् ज्ञेभ्यां बिस्
सूत्रे दत्तं ज्ञेः यः ज्ञेः षष्ठी एकवचनं ज्ञेः सूत्रं ज्ञेर्यः पदच्छेदं ज्ञेः यः इति भवति अस्ति किल तत्र ज्ञेः षष्ठी एकवचनं भवति षष्ठी एकवचनं कस्य शब्दस्य इकारान्त ङि शब्दस्य इकारान्त ङि शब्दस्य सूत्रार्थः ङि इति स्थाने भवितुम् अत्र स्थानिकः ङि और ङे so it becomes ङि it can be understood as ङि also no? प्रतिपद विधानाषष्ठी एक इत्यस्य स्थाने ङेः यादेशः ङेर्यादेशः एकनिमिषम् सुप्रत्यये ङि अपि सप्तमे एकवचने ङि प्रत्ययः अपि अस्ति महादेव महोदय तत्र एकारान्तशब्दः यदि भवति यदि भवति चेत् किं रूपं भविष्यति किं रूपं स्यात् इति अहं न जानामि एकारान्तपुल्लिङ्गशब्दः किमपि नास्ति शब्दमञ्जर्याम् आं शब्दमञ्जर्यां नास्ति तत्र इदानीं एकारस्य विष्णुपरत्वम् अस्ति अतः येः अयौ अयः इति भवति तथापि भवदुक्तरीत्या ये ङेः इति तु षष्ठी वा पञ्चमी वा न भवति तर्हि पञ्चमी ङयः इति भवति यदि एकारान्तशब्दः अस्ति
अस्ति चेदपि हम्म, नयः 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 ज्ञेभ्यां ज्ञेभ्यः नयः नयोः ज्ञयाम् इति भवति षष्ठी एकारान्तशब्दः नयः नयः इति भवति हम्म, इदानीम् अस्माभिः भवतः प्रश्नः दिस् ज्ञेः केन् बि कन्स्ट्रूड् एस् वै इट् इस् ज्ञेः सिक्स् तत्र ज्ञेः एकः तत्र प्रतिपदविधानम् इति अहं विस्मृतवान् परन्तु एषः सन्देहः कुत्रापि पृष्टः तत्र प्रतिपदविधानम् इति अस्ति कदाचित् पाणिनिः किं करोति एकं विभक्तिनिर्देशम् अकृत्वा पदमेव गृह्णाति इदानीं ञे इति पदमेव गृह्णाति तस्य एक प्रतिपदविधानम् इत्यस्य अस्ति कुत्रापि प्रतिपदविधाना षष्ठी इति कारके अपि आगच्छति तदेकवारम् अग्रिमकक्षायां सुहृत् सकाशे पृष्ट्वा पुनः कन्फर्म् करोमि अस्तु परन्तु उत्तमं प्रश्नं सुजाता भगिनी किमपि उत्तरम् आगच्छति वा स्फुरति वा महोदयः पृष्टवान् महादेवजी एतस्मिन् विषये सम्भाषणम् आसीत् आसीत् वा अहम् उक्तवती मो अनुस्वारः इति महा इति षष्ठीविभक्तिः अस्ति किल कुत्र एवम् एकवर्णात्मकः शब्दः चेत् एकविसर्गः यदि स्यात् तदा षष्ठीविभक्तिः पञ्चमी वा भवेत् इति समाधानम् अहं प्राप्तवती ङेः इति विषये एवं वा तदपि चिन्तयामि तद् मया न अवगतम् पद्मा मामि ஆம் சார் இந்த क्वेश्चनக்கு ஏதாவது நான் வெளியில போயிருந்தேன் சார் கொஞ்சம் ஒரு நிமிஷம் சார் சொல்லுங்க சார் இப்ப இங்க ஒருத்தர் क्वेश्चन கேட்டிருக்கா மகாதேவன்ங்கிறவர் ஒரு क्वेश्चन எனக்கு புரியல கிளியரா அது புரியலையா क्वेश्चन என்னன்னாக்கா இந்த ஞேர்யஹா இருக்கு பாருங்க ஆமா ஞேஹ யாதேஷஹான்னு போட்டு கொடுத்திருக்கா இல்லையா ஆமா அந்த ஞேஹங்கிறது ஷஷ்டியா என்னன்னு கேக்குறாரா சார் ஷஷ்டியா எப்படி எப்படி அங்க வந்து ஞேஹேன்னு வந்திருக்கு அது வந்து ஞேங்கிறது ஏகாராந்த சப்தமா இருந்தாக்கா ஞேன்னு வராது ஞேஹேன்னு வராது ஆமா நீன்னு இருந்தா தான் ஏகாராந்த சப்தத்துக்கு வரும் அப்படிங்கிறார் இப்ப மோஸ்ட்லி ஒரு நிமிஷம் ஞே நஸ் ஞே நஸ்ன்னு இருக்கிறது என்ன ஆகும் ஞே அஸ்ஸா ஏஹே இதி ஏகாராந்தாத் ஷஷ்டி ஏகவச்சனம் நது மீ இதி சப்தமி ஏகவச்சனாத் அப்படின்னு கொடுத்திருக்காரு எதுல சித்தாந்த கௌமுதியில பாலமனோரமாலையா ஏ இதி ஏகாராந்தாத் षष्ठी एकवचनम् एकारान्तात् येहे सो महादेवन् महोदय एवमस्ति ङे षष्ठी एकवचनम् अस्ति चेत् ङे इति प्रातिपदिकम् अस्ति ङे इति प्रातिपदिकस्य ङस् इति प्रत्ययः ङे ङे ङस् ङे अस् ङेस् ङेः अवगतं वा yes अहम् I will write it here
எடுத்துக்கலாம்னு பார்த்தேன். இன்னும் இல்லை. நேர்யः इत्यत्र one minute. ஞே नस् ஞே ङेस् महादेवन महोदय अत्र प्रक्रिया एवमस्ति. इदानीम् अत्र स्क्रीन् मध्ये दृश्यते. ङे षष्ठीविभक्तेः प्रत्ययः कः? ङे इति प्रातिपदिकं ङस् ङे अस् ङेस् ङेः एवमेव. अवगतं वा? एषा एव प्रक्रिया. ङे ङस् ङे अस् ङेस् ङेः ङेर्यः. अस्तु, एकारान्तः एव. तत् कौमुद्यामपि अस्ति इति पद्मा मामी उक्तवती किल. अस्तु, अग्रे गच्छामः. ञसिञ्ञसोः स्मात्स्मिनौ ञसिञ्योः स्मात्स्मिनौ इति अस्ति. अत्र एतत्तु अभवत् किल. ञसिञ्योः स्मात्स्मिनौ ञसिञ्योः स्मात्स्मिनौ इत्यत्र अथोऽपि सैस् इत्यत्र अतः सर्वनाम्नस्मै इत्यत्र सर्वनाम्नः इत्यादि अनुवृत्तिः अस्ति. अतः तत्र सूत्रार्थः किम् अस्ति? अतः सर्वनाम्नः ञसिज्ञोः एतौ स्तः. एतौ स्तः इत्युक्ते स्मात्स्मिनौ स्तः. सर्वस्मात् सर्वस्मिन्. तत् प्रक्रिया सर्व ङस् सर्व ङसि सर्व ङस् सर्व अस् सर्वस्मात् सर्व ङि सर्वस्मिन्. एवमेव प्रक्रिया सुलभमस्ति. सूत्रमेव अस्माभिः स्मर्तव्यं. ञसिज्ञोः स्मात्स्मिनौ इति. तत् पञ्चमी उभयत्र पञ्चमी सप्तमी एकमेव सूत्रं. पञ्चमी सप्तमी कार्यं करोति. अग्रिमविषयः षष्ठीविभक्ति बहुवचनस्य विषयः. सर्वेषाम् इति अस्ति. तदा आमी सर्वनाम्नः सुट् इति सूत्रं विद्यते. अत्र आमी सर्वनाम्नः सुट् इत्यत्र पदत्रयं विद्यते. अवर्णात्तात् परस्य सर्वनाम्नः विहितस्य आमः. आमः सर्वनाम्नः विहितस्य आमः सुट् आगमः स्यात्. तत्र नुट् आगमः स्यात्. कुत्र? ह्रस्व नद्यापो नुट् इति नुट् आगमः. अत्र तु नुट् आगमः नास्ति, सुट् आगमः अस्ति. अयमेव विशेषः. सर्वनाम यत्र भवति तत्र सुट् आगमः. अत्र अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य आमः सुट् आगमः स्यात्. येत्वशत्वे कथं तत्र प्रक्रिया इत्युक्ते सर्व आम् इति भवति. सर्व
सुट् इति टित् अस्ति। टित्वात् आद्यन्तौ टकितौ कुत्र भवति? आदौ भवति, आद्यवयवः सन् भवति। अत एव सर्वस् आम् इति अवयवत्वेन तिष्ठति। सर्वासाम् इति भवति। बहुवचने झल्येत्, सर्वेषाम् एत्वं। बहुवचने झल्येत् इति सर्वेषां। बहुवचने झल्येत् इत्यस्य सूत्रार्थः बहुवचने झल्येत् एकारान्तविधिसूत्रं बहुवचने। तस्य सूत्रार्थः यदा यदा सूत्रमागच्छति तदा एकारः। जलादौ बहुवचने सुपि अतो अङ्गस्य एकारः स्यात्। जलादौ बहुवचने सुपि अतः अङ्गस्य एकारः एत्वम् अनेन विधीयते। अतः अङ्गः अस्ति, जलादिः अस्ति। जलादिः इत्युक्ते सकारः जलादिः, बहुवचनमस्ति, सुप् अपि अस्ति, अङ्गस्य एकारः। सर्वे साम् इति भवति। अनन्तरम् अग्रिमसूत्रं सकारस्य षत्वं कर्तुम् अस्माभिः एकमेव सूत्रम् अधीतम्। आदेशप्रत्ययोः। इदानीम् आदेशप्रत्ययोः इति सूत्रार्थः कः? इन् कवर्गाभ्याम् इन् कुभ्यां परस्य, इन् कवर्गाभ्यां वा इन् कुभ्यां वा, इन् कुभ्यां परस्य अपदान्तस्य प्रत्ययावयवस्य यः सकारः तस्य मूर्धन्यादेशः स्यात्। इदानीं प्रत्यावयवसकारः, साम् इति प्रत्यावयवः, तस्य सकारः प्रत्यावयवसकारः अभवत्। तस्य मूर्धन्यादेशः नाम मूर्धा नाम शकारः, मूर्धास्थानवर्णः। तत्तु उक्तं ऋटुरसानां मूर्धा इति अष्टौ वर्णाः सन्ति। ऋकारः, टकारः, टकारः, एवं सर्वं। सकारः स्थानी ईषद्विवृतम् अस्ति। विवार श्वास अघोष बाह्यप्रयत्नः अस्ति। अतः तस्य मूर्धन्य वर्णेषु शकारः एव स्वीक्रियते। इन् कवर्गाभ्यां परतः, इन् कोः, इन् कवर्गाभ्यां परतः, अत्र इन् अस्ति। अतः सर्वेषाम् इति अभवत्। शेषं रामवत् प्रक्रिया इत्युक्ते शेषं रामवत् नाम सर्वः सर्वौ इत्यादि अन्ये तत्र शब्दरूपाणि सन्ति, तेषां प्रक्रिया रामशब्दवत्। एवं विश्वादयोऽप्यदन्ताः इति उक्तम्। विश्वादयोऽप्यदन्ताः इति तत्र अस्ति। तत्र यदि अदन्तशब्दाः सर्वनामशब्दाः सन्ति एवमेव भवति। अत्र इदानीं प्रश्नः मया प्रष्टव्यः। सर्वादिगणे पठितत्वात् सर्वशब्दस्य सर्वनामत्वम् आयातम्। सर्वनामकार्याणि कानि इति प्रश्नः, असैन्मेण्ट् प्रश्नः एवं। सर्वनामकार्याणि कानि इति प्रश्नः। तदा उत्तरं किं दीयते? सर्वनामानि कार्याणि कानि? सूत्रमेव वक्तव्यं। जशस्षि इति तु सर्वनामकार्यं, जशस्षि इति तु सर्वनामकार्यं। सर्वनामशब्दानामेव जचः षि भवति। सर्वनाम्नः स्मै इति तु सर्वनामकार्यम्। आमी सर्वनाम्नः सुट् इति तु सर्वनामकार्यं, सुडागमः। स्मात् स्मिन्, ञसिज्ञोः स्मात् स्मिनौ सर्वनामकार्यं। सर्वनामकार्याणि कानि इति यदा प्रश्नः क्रियते तर्हि अस्माभिः किं वक्तव्यं?
पञ्च सर्वनामकार्याणि सन्ति इति वक्तव्यम्। स्मात्, स्मात्, स्मिन्, स्मै, जशसि, सुट् पञ्च सर्वनामकार्याणि। चत्वारि सूत्राणि पञ्च कार्याणि इति स्मर्तव्यम्। अवगतं वा? इदानीं एकः प्रश्नः इदानीम् आगतं मम। आमः सुडागमः स्यात् इति अस्ति। अवर्णान्तात् परस्य सर्वनाम्नः विहितस्य आमः सुडागमः स्यात्। इदानीं प्रक्रियां पश्यामः। आमः सुडागमः अभवत्। आदेशप्रत्ययोः इति सूत्रार्थः कः? यदागमाः तद्गुणीभूताः पदस्य अपदान्तस्य आदेशस्य यः मूर्धन्यायः यः सः तस्य मूर्धन्यायः। प्रश्नः आसीत्। एवं सर्वशब्दस्य प्रक्रिया ज्ञातम् अस्माभिः। पुनः अग्रिमकक्षायां किञ्चित् वदामि। आमी सर्वनाम्नः सुट् इति विषये मम एव सन्देहः। आमी सर्वनाम्नः सुट् इति सूत्रस्य विषये किञ्चित् अग्रिमकक्षायां पुनः वदामि। यतोपि एकः अंशः तत्र अवशिष्टः इति भाति। यद्यपि प्रक्रिया सर्वं समाप्तं तद् विचारयामि। यदागमास्तद्गुणीभूताः। अस्तु, कौमुदीं दृष्ट्वा विचारयामि। इदानीम् अग्रिमविषयः। अत्र लघुकौमुद्याम् उभशब्दो नित्यं द्विवचनान्तः। एतत् बहु समीचीनः विषयः। उभशब्दः नित्यं द्विवचनान्तः। इदानीं मम प्रश्नः आसीत् सर्वनामकार्याणि कानि इति आसीत्। कोऽपि पुनः वक्तुमर्हति वा? सर्वनामकार्याणि कानि? सर्वनाम्नः स्मै
हा यसिङ्ग्योः स्मात्स्मिनौ हा आमि सर्वनाम्नः सुट् सर्वनामकार्याणि कुत्र कुत्र भवति एकवचन द्विवचने एव सर्वनामकार्याणि भवन्ति किल षष्ठी बहुवचने अपि अस्ति बहुवचने अपि अदे एकवचन बहुवचने सर्वनामकार्याणि भवन्ति आम् द्विवचने नास्ति किल द्विवचने नास्ति इदानीम् उभशब्दः नित्यं द्विवचनान्तः तर्हि अत्र किमर्थं पाठः इति प्रश्नः एषः एव प्रश्नः उभशब्दः नित्यं द्विवचनान्तः उभौ उभाभ्याम् उभयोः तस्य इह पाठः अकजर्थः लघुकौमुदीकारः किं वदति तस्य इह पाठः अकज् अर्थः इदानीम् अस्माभिः सुप्रत्ययेषु सर्वनामकार्याणि कानि इति दृष्टम् उभशब्दः सर्वादीनि सर्वनामानि पट्टिकायां किमर्थं पाणिः गणपाठे किमर्थं प्रविष्टः उभशब्दस्य पाठः किमर्थं सर्वनामगणेषु पाठितवान् पाणिनिः इति प्रश्नः अत्र कार्यं तु एकवचनं बहुवचनकार्यमेव अस्ति स्मात्स्मिनौ इत्यादि द्विवचनकार्यं किमपि नास्ति अतः तस्य सर्वादिगणे पाठः एव व्यर्थः इति कोऽपि प्रश्नः कोऽपि वदति चेत् तस्य इह पाठः अकच् अर्थः अकच् इदानीम् अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति सूत्रं विद्यते तद् पञ्चमाध्यायस्य एकं सूत्रं तत् कुत्र आगच्छति लघुकौमुद्याम् इति अहं तु न जानामि परन्तु अत्रैव ज्ञास्यामः अव्ययसर्वनाम्नाम् अकच् प्राक्तेः तत् अत्र पञ्चपदानि सन्ति अव्ययसर्वनाम्नाम् अकच् न चत्वारि पदानि सन्ति अव्ययसर्वनाम्नाम् अकच् प्राक्तेः ते टी इत्युक्ते किम् टी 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 संज्ञा टी संज्ञा स्मृतं वा अचोन्त्यादि टी टी संज्ञा आगता किल अचो अन्त्यादि टी अचो अन्त्यादि टी इदानीं मध्ये अचां मध्ये यः अन्तः सः आदिः यस्य तत् टी संज्ञा तत् टी संज्ञं स्यात् इदानीम् उभशब्दस्य किं भवति उभशब्दस्य उभौ इति द्विवचनप्रयोगः परन्तु उभ किं भवति अव्यय उभशब्दस्य टिवर्णः अकारः प्राक्टेः प्राक् टिवर्णः प्राक् टिवर्ण अकच् देयर इज अ प्रत्यय अकच् which is added प्रत्यय न प्रत्यय इट्स नॉट अ प्रत्यय आगम अकच् इति आगमः तत्र चकारः गच्छति अक् इति आगमः भवति आद्यन्तौ टकितौ कित् अस्ति अतः टकितौ अन्त्यावयवः सन् भवति अतः उभ अक् इति तन्मध्ये उपविशति अक् इति उभक इति शब्दस्य सिद्धिः भवति यदि उभशब्दः सर्वनामगणे न पाठितः पाणिनिना तर्हि उभक इति रूपसिद्धिः उभक इत्यस्य निष्पत्तिः न स्यात् उभक इत्यस्य रूपमेव न स्यात् अस्माभिः उभशब्दस्य सर्वनामसंज्ञा यदि भवति चेत् तदा एव अकच् प्रत्ययः भवति तदा एव उभकौ इति रूपसिद्धिः भवति उभकौ इति रूपसिद्धिः अतः यद्यपि
सुब्विहितानि सर्वनामकार्याणि पञ्च एव सन्ति तथापि सुबेतर सुप् इतर सर्वनामकार्याणि अपि भवन्ति यथा अव्ययसर्वनाम्नाम् अकच् प्राक्तेः इति अकच् प्रत्ययः अव्ययानां भवति सर्वनाम्नां भवति अन्येषां न भवति अकच् प्रत्ययः उभकौ इति अस्माकं रूपम् आवश्यकम् उभकौ इति रूपसिद्ध्यर्थं पाणिनिः किं कृतवान् उभशब्दस्य पाठं सर्वादिगणे पाठितवान् यद्यपि तस्य प्रयोजनम् इह नास्ति उभक इत्यत्र अस्ति अत एव तत्र उच्यते तस्य इह पाठः अकच् अर्थः अकच् प्रत्यय सहित उभकौ इति रूपसिद्धिः करणीयः अस्माकं तदर्थम् आवश्यकम् इति उत्तरम् नेक्स्ट उभय शब्दस्य द्विवचनं नास्ति इति तु उभौ अवयौ यस्य अवयविनः सः उभयः उभयो मणिः इति तु प्रसिद्धमस्ति वेदान्ते उभयो मणिः एकः एव मणिः अस्ति परन्तु मणिमध्ये तत्र स्फटिकलिङ्गमध्ये एकस्मिन् भागे रक्तवर्णः अस्ति एकस्मिन् भागे स्फटिकवर्णः अस्ति श्वेतवर्णः अस्ति तदा उभयो मणिः इति प्रयोगः क्रियते प्रयोगं दृष्ट्वा एव शब्दः आगतः उभयो मणिः इति उभये देवमनुष्याः इति महाभाष्ये प्रयोगः अस्ति एवम् उभयो मणिः इत्यत्र उभयशब्दस्य द्विवचनं नास्ति इति कैयटः वयं तु द्विवचनं नास्ति इति स्वीकुर्मः यतोहि लघुकौमुदीकारः अपि उक्तवान् उभयशब्दस्य द्विवचनं नास्ति इति उभयशब्दस्य रूपं तर्हि कथं भवति उभयः उभये उभयस्मै उभयस्मात् उभयस्मिन् उभयेषां यत्र यत्र सर्वनामकार्याणि भवन्ति तत्र तत्र सर्वशब्दवत् प्रक्रियारूपम् अवगतं वा एतावत्पर्यन्तम् अवगतं वा एतावत् शारदा भगिनी अहं जी अवगतं जी अवगतं डतरडतमौ प्रत्ययौ इति अग्रिमकक्षायां पश्यामः तस्य विषये किमपि कतर कतम यतर यतम इत्यादि शब्दानां निष्पत्तिः करणीया तदग्रिमकक्षायां पश्यामः इदानीम् एकः प्रश्नः किमपि अवशिष्टः वा प्रश्नः मया उत्तरं दातव्यम् इति This volume is not steady. Sometimes it is very low, sometimes audio quality not very good. This webinar, GoToWebinar has reduced. Even we are using this in office also. Somehow this line is what I can do is.